सर्वेभ्यः नमो नमः। मम नाम श्रीधरः। अन्य एक भक्तिगीतं संस्कृते उपहरितुम् अति आनन्दम् अनुभवामि। विष्णुसहस्रनामस्तोत्रे भीष्माचार्याः हरेः सहस्रनामानि उपदेशितवान् इति सर्वे जानन्ति। परन्तु प्रत्येकनामानन्तरम् एक रुचिकरकथाम् अस्ति इति जानाति वा? एतद् गीतं केचन तानि नामानि सूचयति। एतद् गीतं मया सिंहपूर्यां श्लोके। गीतस्य सङ्गीतम् एकप्रसिद्ध हिन्दीभाषायाः गीते आधारितः अस्ति। नवगायकः निर्देशराजा भरद्वाजमहोदयः एतद् गीतं गायति। गीतस्य शीर्षकः हरिमधुरनामानि। आगच्छन्तु, वयं युगपत् शृण्वामः। धन्यवादः। हरिमधुरनामानि। विष्णवे नमः। वषट्काराय नमः। भूतभव्याय नमः। सङ्कटे अस्मि किं नाम्ना त्वाघोषम्। भीष्मेण गद्यते सहस्रं प्रत्येकं कथाम्येकं तनीय सर्वान् गृह्णात् शरणं भवत निश्चयम्। भीष्मेण गद्यते सहस्रं प्रत्येकं कथाम्येकं तनीय सर्वान् गृह्णात् शरणं भवत निश्चयम्। अव्ययः नाम्ना त्वा ययातिं गर्वमलूनात्। अव्ययः नाम्ना त्वा ययातिं गर्वमलूनात्। पुरुषनाम्ना त्वा परधर्मराज्ञः स्नेहं स्वीकृत। इत्येव वीणामि तव उपचारं सर्वं समानं सर्वं समानं सर्वं समानं। भीष्मेण गद्यते सहस्रं प्रत्येकं कथाम्येकं तनीय सर्वान् गृह्णात् शरणं भवत निश्चयम्। क्षेत्रज्ञं त्वा कथेयं वा केशवं त्वा कथेयं। क्षेत्रज्ञं त्वा कथेयं वा केशवं त्वा कथेयं।
त्वसमीपे तु सर्वान् चितन्ति न काचित् मम विनति त्वायित्येव सर्वं रक्षतु सर्वं रक्षतु सर्वं रक्षतु भीष्मेण दद्यते सहस्रं प्रत्येकं कथान्येकं तनीय सर्वान् गृहाणाचरणं भवत निश्चयम् भीष्मेण दद्यते सहस्रं प्रत्येकं कथान्येकं तनीय सर्वान् गृहाणाचरणं भवत निश्चयम्